समाख्या पद्धतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। वन्दे विष्णुपदासक्तम् वन्दे विष्णुपदासक्तम् वन्दे विष्णुपदासक्तम्। तमृषिं तां च पादुकाम् तमृषिं तां च पादुकाम् तमृषिं तां च पादुकाम्। यथार्था षट्जित्संज्ञा यथार्था षट्जित्संज्ञा यथार्था षट्जित्संज्ञा। मच्चित्तविजयाद्ययोः मच्चित्तविजयाद्ययोः मच्चित्तविजयाद्ययोः। द्रमिडोपनिषन्निदेशशून्यान् द्रमिडोपनिषन्निदेशशून्यान् द्रमिडोपनिषन्निदेशशून्यान्। अपि लक्ष्मीरमणाय रोचयिष्यन् अपि लक्ष्मीरमणाय रोचयिष्यन् अपि लक्ष्मीरमणाय रोचयिष्यन्। ध्रुवमाविशति स्म पादुकात्मा ध्रुवमाविशति स्म पादुकात्मा ध्रुवमाविशति स्म पादुकात्मा। षट्कोपस्वयमेव माननीयः षट्कोपस्वयमेव माननीयः षट्कोपस्वयमेव माननीयः। नियतं मणिपादुके दधानः नियतं मणिपादुके दधानः नियतं मणिपादुके दधानः। समुनिस्ते षट्कोपयित्यभिख्याम् समुनिस्ते षट्कोपयित्यभिख्याम् समुनिस्ते षट्कोपयित्यभिख्याम्। त्वदुपाश्रितपादजातवंश त्वदुपाश्रितपादजातवंश त्वदुपाश्रितपादजातवंश। प्रतिपत्यै परमाततानरूपम् प्रतिपत्यै परमाततानरूपम् प्रतिपत्यै परमाततानरूपम्। मुनिना मणिपादुके त्वया च मुनिना मणिपादुके त्वया च मुनिना मणिपादुके त्वया च। प्रथिताभ्याम् षट्कोपसंज्ञयैव प्रथिताभ्याम् षट्कोपसंज्ञयैव प्रथिताभ्याम् षट्कोपसंज्ञयैव। द्वितयम् सकलोपजीव्यमासीत् द्वितयम् सकलोपजीव्यमासीत् द्वितयम् सकलोपजीव्यमासीत्। प्रथमेन श्रुतिरन्यतस्तदर्थः प्रथमेन श्रुतिरन्यतस्तदर्थः प्रथमेन श्रुतिरन्यतस्तदर्थः। आकर्ण्यकर्णामृतमात्मवन्तः आकर्ण्यकर्णामृतमात्मवन्तः आकर्ण्यकर्णामृतमात्मवन्तः। गाथासहस्रम् षट्कोपसूरेः गाथासहस्रम् षट्कोपसूरेः गाथासहस्रम् षट्कोपसूरेः। मञ्जुप्रणादाम् मणिपादुके त्वाम् मञ्जुप्रणादाम् मणिपादुके त्वाम् मञ्जुप्रणादाम् मणिपादुके त्वाम्। तदेकनामानमनुस्मरन्ति तदेकनामानमनुस्मरन्ति तदेकनामानमनुस्मरन्ति। यः सप्तपर्वव्यवधानतुङ्गाम् यः सप्तपर्वव्यवधानतुङ्गाम् यः सप्तपर्वव्यवधानतुङ्गाम्। शेषत्वकाष्ठामभजन्मुरारेः शेषत्वकाष्ठामभजन्मुरारेः शेषत्वकाष्ठामभजन्मुरारेः। तस्यापि नामोद्वहनात्त्वयासौ तस्यापि नामोद्वहनात्त्वयासौ तस्यापि नामोद्वहनात्त्वयासौ। लघूकृतो भूच्छतकोपसूरिः लघूकृतो भूच्छतकोपसूरिः लघूकृतो भूच्छतकोपसूरिः। शय्यात्मना मधुरिपोरशिशेषभूता। शय्यात्मना मधुरिपोरशिशेषभूता शय्यात्मना मधुरिपोरशिशेषभूता पादाश्रयेण च पुनर्द्विगुणीकृतं तत् पादाश्रयेण च पुनर्द्विगुणीकृतं तत् पादाश्रयेण च पुनर्द्विगुणीकृतं तत् भूयोऽपि भागवत शेषतया तदेव भूयोऽपि भागवत शेषतया तदेव भूयोऽपि भागवत शेषतया तदेव व्यङ्क्तुम् पदावनिशठारिपदम् बिभर्षि व्यङ्क्तुम् पदावनिशठारिपदम् बिभर्षि व्यङ्क्तुम् पदावनिशठारिपदम् बिभर्षि पद्येन देवि शठकोपमुनिस्तवासीत् पद्येन देवि शठकोपमुनिस्तवासीत् पद्येन देवि शठकोपमुनिस्तवासीत् तस्यापि नामवहनान्मणिपादुके त्वम् तस्यापि नामवहनान्मणिपादुके त्वम् तस्यापि नामवहनान्मणिपादुके त्वम् शेषी बभूव युवयोरपि शेषशायी शेषी बभूव युवयोरपि शेषशायी शेषी बभूव युवयोरपि शेषशायी शेषं त्वशेषमपि शेषपदे स्थितं वः शेषं त्वशेषमपि शेषपदे स्थितं वः शेषं त्वशेषमपि शेषपदे स्थितं वः विन्ध्यस्तम्भादविहतगतेर्विश्वगातान्तसिन्धोः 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 कुम्भीसूनोरसुरकबलग्रासिनः स्वैरभाषा कुम्भीसूनोरसुरकबलग्रासिनः स्वैरभाषा कुम्भीसूनोरसुरकबलग्रासिनः स्वैरभाषा नित्यम् जाता शठरिपुतनोर्निष्पतन्ती मुखात्ते नित्यम् जाता शठरिपुतनोर्निष्पतन्ती मुखात्ते नित्यम् जाता शठरिपुतनोर्निष्पतन्ती मुखात्ते प्राचीनानाम् श्रुतिपरिषदाम् पादुके पूर्वगण्या प्राचीनानाम् श्रुतिपरिषदाम् पादुके पूर्वगण्या प्राचीनानाम् श्रुतिपरिषदाम् पादुके पूर्वगण्या शठकोप इति समाख्या शठकोप इति समाख्या शठकोप इति समाख्या तव रङ्गधुरीन पादुके युक्ता तव रङ्गधुरीन पादुके युक्ता तव रङ्गधुरीन पादुके युक्ता सूते सहस्रमेवम् सूते सहस्रमेवम् सूते सहस्रमेवम् सूक्ति स्वयमेव जन्मया भवति सूक्ति स्वयमेव जन्मया भवति सूक्ति स्वयमेव जन्मया भवति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्री पादुका सहस्रे समाख्या पद्धतिः द्वितीया।